तत्र अंतर्मुखतया शिवस्य निर्विकल्पबोधः निर्विकल्प शिवबोधसत्फलः तत्र निर्विकल्पबोधः अत्रापि स्वात्माभेदेनाभ्युगमः एव तावत् आगमिकानां मतेपि एवमेव अर्थान्तरे एवमेव भवति। बीजमम्मतव पंचधोतित स्फारित प्रगुण देवताक्रम सिद्धिदोयम अपरीत जृंभणः अपरीतः जृंभणेन ये स्फारेण अपरामृष्टः यह प्रकाश सोऽन्तचक्रः यह प्रकाशभूतः स अंतश्चक्रे अंतश्चक्रे अंतिमे चक्रे अंतःचक्रे अंतः नाम सप्तमे षोडशे चक्रे षष्ठे चक्रे षष्ठः भवति आज्ञाचक्र सप्तमे चक्रे अंतश्चक्रे तस्य एवं विधः फलं भवति। चिद्गगनरूपं शम्भुधाम सामरस्येन अधिष्ठाय सामरस्येन अधिष्ठाय स्थिता शक्तिः अम्बरेश्वरी इति शक्तिरूपे धामनि तद्विकृतिरूपेण स्थिता शक्तिः खेचरी इति तदनुयोगरूपे सविकल्पसमाधिरूपे। अत्र योगः नाम सविकल्पसमाधि। यतः योगः सविकल्पे समाधिरूपे तदनुयोगरूपे सविकल्पसमाधिरूपे धामनि स्थिता सूक्ष्मेन्द्रियवृत्तिरूपा शक्तिर्भूचरी इति नाम्ना ज्ञायते। तत्पुरा असकृत् आवृत्तम् सूक्ष्मेन्द्रियवृत्तिरूपा शक्तिः भूचरी ततो मंत्ररूपे धामनि तदवर्णरूपेण स्थिता शक्तिः दिक्चरी। सूक्ष्मेन्द्रियवृत्तिरूपा भूचरी और तत्र भूचरी भवति किं गंधहारिणी किमासीत् भविवटजी गंधहारिणी गंधहारिणी भवति भूचरी वृत्ति सूक्ष्मेन्द्रियवृत्तिरूपा शक्तिर्भूचरी ततो मंत्ररूपे धामनि तत्तद्वर्णरूपेण स्थिता शक्तिर्दिक्चरी इति इमम् आगमार्थम् उपदर्शयन् मातरं स्तौति। पठ्यतां शम्भुधां निपतिताम्बरेश्वरी शंभुधाम निपतितांबरेश्वरी शक्तिधामनि ततो नुखेचरी शक्तिधाम ततो नुखेचरी पूचरी त्वमनुयोगधाम्न्यतो भूचरी त्वनुयोग धाप्यतो दिक्चरी तदनुमन्त्रधामनि। दिक्चरी तदत्र अन्यत्र प्रक्रियासु त्रिधा धामं निबोधता इति वाक्यम् आगच्छति। त्रिषु धामसु यद्भोक्ता तो अत्र आगमिकानां धामः शंभुधाम शक्तिधाम योगधाम और मंत्रधाम कति विधा जाता एक द्वि त्रिहि चतुर्विधा। शंभुधामनि पतितांबरेश्वरी शक्तिधामनि पतितानाम तत्र व्याप्नोति तत्र स्थिता भवति अम्बरेश्वरी व्योमगाम्बा तत्र अस्माकं किं भवति व्योमगाम्बा व्योमचारिणी व्योमस्था व्योमेश्वरी और एवं चिदाभास व्योमाम्बा एका एव भगवती। यदानीं अम्बरेश्वरी अर्थात गगनचक्रस्य गगनचक्रे चक्रम् अधितिष्ठति तदानीं सा किं भवति शंभुधाम शंभुधामनि अम्बरेश्वरी भवति शक्तिधामनि खेचरी भवति और योगधामनि भूचरी भवति मंत्रधामनि दिक्चरी भवति। तो अयम निगत व्याख्याता अर्थात ये धाम शंभु शक्ति और योग मंत्र धाम एतेषु गता एतेषु स्थिता भगवत्याः अम्बरेश्वरी खेचरी ये अम्बरेश्वरी मन्ये खेचरी इत्यस्मात् पृथक् वर्तते। अम्बरेश्वरी खेचरी भूचरी दिक्चरी इति नामधेया भवति। यद्वा भूचरी अम्बरेश्वरी शंभुधामनि निवसति शक्तिधामनि खेचरी निवसति योगधामनि भूचरी भवति मंत्रधामनि दिक्चरी भवति। प्रागुक्तानां चतुस्रीणां शक्तीनां पंचमी शक्तिः गोचरी नाम सा च गोचरी स्थूलेन्द्रियवृत्तिरूपे ज्ञाने स्फुरति। अस्य पूर्वम् एकस्मिन् द्वित्रि श्लोकेभ्यः सम्यक् निरूपणं जातम्। सम्यक् रूप ज्ञाने स्फुरति इंद्रिय वृत्ति
ज्ञानत्वं च प्रकाशात्मकरुद्रवैभवात् एवं प्रागुक्तरीत्या पंचसु धामसु शक्तेः क्रमसत्त्वेऽपि यत्र शिवशक्त्योः सामरस्यं तस्मिन् निराश्रये पदे न शक्तेः कश्चन क्रमः। यत्र आश्रयः निराश्रय पदे शक्तेः एवं विध क्रमः न भवति। क्रमः क्व भवति? यत्र अम्बरेश्वरी, खेचरी, भूचरी और दिक्चरी आसु दशासु अर्थात साश्रय दशासु साश्रये पदे शक्तेः क्रमः भवति, निराश्रये क्रमः न भवति। तत्र शक्तेः पार्थक्येन अवस्थानाद् इति आगमसिद्धान्तं तत्र किमर्थं न भवति? यतो हि शक्तयः तत्र साश्रये साश्रये पदे पार्थक्येन अवतिष्ठन्ति। शक्तयः पार्थक्येन पृथक् पृथक् अवतिष्ठन्ति। तत्तद्धामसु तत्तत् शक्त्याकारतां प्राप्य पृथक् पृथक् अवस्थितिर्भवति। अत एव तत्र क्रमः न भवति, न कश्चन क्रमः। पंचमं झटिति पातुकक्रमात् पंचमं झटति पातुकक्रमा ईयुषी ईश्वरशिरौद्रवैभवात् धीयुषीश्वर शिरोद्रवैभवात् ज्ञानधाम्नि निखिलेषु गोचरी ज्ञानधाम निखिलेशि गोचरी न क्रमस्तव निराश्रये पदे। न क्रमस्तव निराश्रये पदे। चतुर्णां व्याख्यानं जातं, निरूपणं जातम्। इदानीं पंचमं झटिति पातुकक्रमात्। झट् पातुकः ये चतुर्थे क्रमे झटिति भगवत्याः किं भवति? देव्याः संक्रमः भवति। ईयुषी स्फुरद्सि रौद्रवैभवात्। तत्र वैभवः पंचमे यदानीं चतुर्णां चतुर्णां चतुरान् अतीत्य यदानीं चतुर्विधान् अतीत्य पंचमे प्रविविक्षति प्रविशिष्यति प्रविष्टुमिच्छति तदानीं रौद्ररूपं धारयति, अर्थात रौद्रवैभवः भवति देव्याः। ज्ञानधाम्नि पंचमे ज्ञानधाम्नि निखिलेषु गोचरी न क्रमस्तव निराश्रये पदे। ज्ञानधाम्नि हे निखिलेशी सर्वेश्वरी हे गोचरी। तत्र गोचरी नाम इंद्रियाणि इंद्रियादीनाम् इंद्रियवृत्तेः ज्ञानं प्रकाशात्मकत्वात् रौद्रवैभवात् एवं प्रागुक्तरीत्या पंचसु धामसु क्रमसत्त्वेऽपि तत्र गोचरी नाम इंद्रियादिभ्यः स्थूल इंद्रिय वृत्तिर्ज्ञानत्वं प्रकाशात्मकत्वं रौद्रवैभवात्। रौद्रस्य क्रियाशक्ति प्राधान्यात् रौद्रः रौद्री भवति। अतएव रौद्रवैभवात् पातुकक्रमात् उत्पतन्ति। पतुतः पतितो यश्चतुर्थः क्रमः तस्मादनन्तरं पंचमं क्रमं ईयुषी भगवती निखिलेश्वरी सती अपि गोचरी इति पथां प्राप्नोति। तस्मिन् गोचरी दशायां प्राप्तायाः न क्रमस्तव निराश्रये। एतावता तु क्रमः भवति गोचरी पर्यन्तम्, किन्तु निराश्रये पदे क्रमः न भवति। तत्र सर्वेषां यद्वा सर्वासां शक्तीनां पार्थक्येन अवस्थित्य तत्र क्रमः न भवति इति तस्य पदसंगति। हे निखिलेशी पातुकक्रमात् प्रागुक्तं क्रमचतुष्टये पातुकः पतितो यश्चतुर्थः क्रमः तस्मादनन्तरं पंचमं क्रमम् ईयुषी। अत्र यदि क्रमः न भवति निराश्रये पदे तदु प्रथमे द्वितीये तृतीये शक्तिधामात् मंत्रधामात् शिवधामात् एक कस्मिंश्चिदपि कमपि धामम् आश्रित्य चतुर्थे पंचमे प्रवेशः शक्यते। ज्ञानधाम्नि निखिलेषु गोचरी। ज्ञानधाम्नि यः पंचमे यत् किं भवति? पंचमे अवस्थितिर्भवति। तस्माद् अनन्तरं पंचमं क्रमम् ईयुषी। पंचमः क्रमः अत्र ये क्रमपक्षे तु पंचमः भवति अनाख्यः। अनाख्या अस्मिन् कृतौ अस्मिन् महाकविना अनाख्या इति पदं प्रयुक्तं। तुरीयातीत तुरीयं तुरीयातीतै अनाख्या भवति। अनाख्या और भाषा, अनाख्य और भाषा इति पंचमक्रमः भवति अनाख्य तुरीयातीतम्।
तो तत्र ईयुषी प्राप्तवती च ज्ञानधाम्नि प्रागुक्तरूपे ज्ञाने एव धामनि गोचरी भूत्वा रौद्रवैभवात् स्फुरणात्मकस्य रुद्रस्य यद्वैभवं सामर्थ्यं तद्बलात् स्फुरति। एवं पंचसु धामसु तव तत्तद्रूपैः क्रमसत्त्वेऽपि निराश्रये पदे शिवशक्त्योः सामरस्यवान् तत्र क्रमो नास्ति। अत्र पार्थक्येन स्थित्या शक्तीनां पार्थक्येन स्थित्या क्रमः नास्ति। अत्र क्रमसत्त्वेऽपि निराश्रये पदे शिवशक्त्योः सामरस्यवान् तव सामरस्य शिवयोः अविनाभावात् तत्र क्रमः तत्र न भवति। अर्थात् क्रमोत्तीर्ण अवस्था अक्रम अवस्था भवति अनाख्या। तदानीं तव शिवात् पृथक्सत्ताया अभावात् तव तत्तद्धामसु क्रमापादिका क्रम अपादिकानाम् इन्द्रियवृत्तीनां तदानीं तत्र अभावात् च अपि क्रमः न भवति। क्रमाभावे अपरः हेतुः अत्र अपरा युक्तिः दीयते। तत्तद्धामसु क्रमापादिकानां क्रमः भवति इन्द्रियवृत्तीनां अनुसारेण। तत्र यतो हि इन्द्रियवृत्तयः न सन्ति अत एव आसाम् इन्द्रियवृत्तीनाम् अभावात् तत्तद्धामसु अर्थात् गोचरी इत्यस्मादपि परतरे धामनि क्रमः न भवति। शोभनम्। जी स्वामीचरण। प्रागुक्ता पंच गौचरी प्रवृत्तयः शक्तयस्तत्तद्धामसु इन्द्रियवृत्तिविशेषा एव। तत्र च पंचवाहानां प्राणरूपाणां वृत्तिविशेषा अपि अनुगताः। अत्र अस्माकं ये ब्रह्मसूत्रे अग्रे अध्येष्यामः। तत् अस्माभिः केवलं श्रीखण्डभाष्यं प्रथमाध्यायमात्रम् अधीयते। पंचजनाधिकरणं पंचजनाधिकरणे ये पंचजनाः वृत्तयः वा प्राणाः वा पंच प्राणवृत्तयः वा प्रमाणादि पंचवृत्तयः वा इति तत्र मीमांसितम्। तो शाङ्करमते वृत्तयः प्राणा एव पंचजनाधिकरणे ये पंचजना ये तस्मिन् वेदे संहितायामपि पठ्यते। पंचजना अदितिर्जातम् अदितिर्जनित्वं वर्तते न वा? जी बहुत ही सुंदर। पंचजनाः ये पंचजना इति पदेन किमपि प्रेतं भवतां मिश्रामाभागाः जानन्ति। पंचजना इति पदेन किमपि किं गृह्यते? पंचजना अदितिर्जातम् अदितिर्जनित्वम्। देवता विषय का अर्थ अस्ति तत्र पंचजना तो देवता इत्यनेन पंचजनाः इन्द्रियवृत्तयः अपि देवता। यतो हि देवेभ्यः उपकृता इव इन्द्रियाणि स्वविषयान् गृह्णन्ति। अत एव पंचजनाः इति पदेन इन्द्रियाणाम् अधिष्ठातारः देवता इत्यपि अर्थः ऊहितः। गोचरे प्रवृत्तयः शक्तयः तत्तद्धामसु इन्द्रियवृत्तिविशेषाः एव। तत्र पंचवाहानां प्राणरूपाणाम् अत्र इभ्यः टीकाकर्तुः व्याख्यात्रिणा अस्माकं मतमपि स्वीकृतं। पंचवाहानां प्राणरूपाणां वृत्तिविशेषा अपि अनुगताः। तो प्राणा एव शाङ्करभाष्ये पंचजनाधिकरणे पंचप्राणा एव पंचवृत्तयः, न तु चित्तवृत्तयः और न तु इन्द्रियाणां वृत्तयः। अत एव उपनिषत्सु इन्द्रियाणि अपि तत्र तत्र प्राणपदेन उपदिश्यन्ते। इन्द्रियाणामपि क्वचित् इन्द्रियेषु तत्र पंचजनाधिकरणे पंचप्राणाः अपि इन्द्रियाणां कृतेपि क्वचित् प्राण इति पदं प्रयुज्यते। ते च द्वयेपि वृत्तिविशेषाः व्युत्थाने सविकल्पसमाधौ च वर्तन्ते। निर्विकल्पे निद्रायां च प्राणानां वृत्तय एव अवशिष्यन्ते। इन्द्रियवृत्तयस्तु विषयैः सह तत्र न भवन्ति। तत्र प्राणस्य अत्र कारिकायाम् ईश्वरप्रतिविज्ञाकारिकायां कस्मिन् वर्तते आगम संग्रहार्थे यद्वा कस्मिंश्चित् प्रकरणे वर्तते। प्राणः भवति जाग्रत्, प्राणः भवति जाग्रत्, अपानः भवति स्वप्नम्,
और समानं समानं सुषुप्तिः भवति, समानः भवति सुषुप्तिः, उदानः भवति तुरीय और व्यानं व्यानः भवति तुरीयातीतः। तो एतेषामेव तत्र ज्ञानादीनामेव तत्र सकल विज्ञानाकल प्रलयाकल मंत्र मंत्रमहेश्वर इत्यादि रूपेण स्थितिर्वर्तते। निर्विकल्पे निद्रायां च प्राणानां वृत्तय एव अवशिष्यन्ते। तद् निर्विकल्पे प्राणस्य सञ्चारः यथावत् भवति निर्विकल्प समाधौ, इन्द्रियवृत्तयस्तु विषये सा तत्र न भवन्ति। यत्र निर्विकल्प निराशे निर्विकल्प यतः निर्विकल्प बोधः शिवस्य निर्विकल्प बोधः तत्र समाधि निर्विकल्प समाधि दशायां स्यात्। निद्रायां प्राणानां वृत्तय एव अवशिष्यन्ते, इन्द्रियवृत्तयस्तु विषयेषः तत्र न भवन्ति। निर्विकल्पे प्राणस्य निरोधेऽपि तस्मिन् देशे प्राणस्य निरुद्धस्यापि तत्रैव कश्चन दुर्लक्ष्यो व्यापारो अस्त्येव। तो निर्विकल्पे प्राणस्य निरोधः तत्र निरोधः नाम प्राणस्य तत्र किं भवति, प्रविलापनं भवति। प्राणस्य प्राणापानयोः तत्र भवति ऐक्यं। प्राणापानयोः सन्धिस्थानात् नादः निर्गच्छति, तं नादम् अनुसृत्य एव निर्विकल्पः भवति। तस्मिन् देशे प्राणस्य निरुद्धस्यापि तत्रैव कश्चन दुर्लक्ष्यो व्यापारो अस्त्येव। अर्थात् प्राणः निर्विकल्प समाधौ अपि प्राणः तत्र निरुद्धस्यापि प्राणस्य निरोधः तत्र आयामः इति पदेन प्रयुज्यते। प्राणायामे आयामः भवति नियन्त्रणं, निरोधः भवति कुम्भकादि-अवस्थासु प्राणवृत्तेः संशयः, वाहच्छेदः। वाहच्छेदे सति अपि तत्र कश्चन दुर्लक्षो व्यापारः अस्त्येव प्राणस्य स्वरूपलोपाभावात्। प्राणस्य एकान्ततः लोपः न भवति। तस्याम् अवस्थायाम् अर्थात् निर्विकल्पावस्थायां निलीना गोचर्यादिका शक्तयः पंचवाहमय शक्तिरूपा इव ताश्च शक्ति गर्भीकृत्य इंद्रियवृत्तिः तदविषयाश्च सुसंगृह्य महाशक्तिः स्वप्रकाश संवित् सामरस्यम् आपन्ना भासत इति आगमसिद्ध्यर्थम् अर्थजातम् उपन्यस्यन् मातरम् स्तौति। इदानीं पंचवाहमय शक्तिरूपं शक्तिगृहीतं रूपं शक्तिगृहीतम् इंद्रियवृत्तीनां तत्तद् विषयेभ्यः वृत्तीनाम् उपसंहारानन्तरं महाशक्तिः यदानीं स्वप्रकाश संविद सामरस्यापन्ना स्वप्रकाश संविदा सामरस्यम् आपन्ना भासते इति इति आगमन सिद्धम अर्थम इति आगम सिद्धम अर्थजातम उपन्यस्यन् मातरं स्तौति। प्राणवृत्तिः तत्र भवत्येव निर्विकल्पदशायां, किन्तु यदानीम् इंद्रिय विषयेभ्यः सुसंगृह्य शक्तिः स्वप्रकाश संविदा अर्थात प्रकाशात्मना प्रकाश विमर्शयोः अविनाभावदशायां किं भवति तत्र सामरस्यम् आपन्ना भासते। इंद्रिय गोचर्याः शक्तयः पंच महाशक्ति ताश्च शक्तिगर्भीकृत्य इंद्रियवृत्तिः तद्विषयाश्च सुसंगृह्य महाशक्तिः स्वप्रकाश संवित् सामरस्यम् आपन्ना भासत इति आगम सिद्धम् अर्थजातम् उपन्यस्यन् मातरं स्तौति। ज्ञानद प्रभृति पंचमं शिवे ज्ञानतः प्रवृत्ति पंचमं शिवे यत्त्वमत्र परिचिन्नभस्तनुः यत्त्वमत्र परिचिन्नवस्तनुः पंचवाहमय शक्ति गर्भिणी पंचवामय शक्ति गर्भिणी भाससे प्रथनकेतघस्मरी। भाससे प्रथनकेतघस्मरी। तो हे शिवे भवती प्रथनकेतघस्मरी प्रथनस्य यत् केतम् अर्थात विषयाः प्रथनस्य यत् स्थानम् अवस्थितिः निवासः यत्र यस्मिन् प्रथनं भवति
सृष्टेः प्रपञ्चस्य प्रथनकेता विषयाः तान् घस्मरी तासां प्रविलापने निरताः। ये घस्मरी अत्र ताच्छील्येऽपि अर्थे घस्मरी इति पदं समीचीनं वर्तते। प्रथनकेतम् आत्मसात् कर्तुं शीलम् अस्याः इति प्रथनकेतघस्मरी त्वं भाससे। भाससे स्वप्रकाशात्मना भाससे। तत्र प्रकाश भाव भेदाभावात् तत्र स्वपरत्व भावः न भवति, अत एव स्वसंविदाकारतया भवति भाससे। क्व भाससे? परचिन्नभस्तनु त्वमत्र परचिन्नभस्तनुः तव शरीरं परमाकाश रूप महाव्योमाकारे त्वदनुभवशीलो विजयते। महाव्योमाकारः परचित् नभरूपी रूपम् एव यस्याः शरीरं तादृशी भूत्वा भवति। तत्र पंचमे ज्ञानतः प्रवृत्ति पंचमः प्रथमः ज्ञानं भवति चिन्मात्रं, ततः ये ज्ञानम् अनेनापि ज्ञानम् इत्यस्य अर्थः एवमेव कृतम्। ज्ञानतः प्रवृत्ति पंचमं शिवे शंभुं यावत्। तत्र ज्ञानं विद्या इत्यस्यापि पर्यायः भवितुं शक्यते। ज्ञानं सिद्धविद्या, तदनन्तरं किं भवति? ईश्वरः, तदनन्तरं भवति प्रथमा विद्या, द्वितीयम् ईश्वरः, तृतीयः सदाशिवः, चतुर्थः शक्तिः, पंचमः शिवः। तो शुद्धविद्यामारभ्य पंचमं शिवपर्यन्तं यत् त्वमत्र परचिन्नभस्तनुः तत्र भवति कीदृशी चिदाकाशरूपेण भासते। पंचवाहमय शक्ति गर्भिणी, ये पंचवाहानां तत्र यद्यपि प्रविलापनं जातं तथापि तत्र शक्ति गर्भिणी पंचवाहमय या शक्तिः सापि तस्यामेव निगृहीता वर्तते। ये बटधान्यकणिकान्यायेन पंचवाहमय शक्ति गर्भिणी भवति। प्रथनकेतभस्मरी, प्रथनकेतः तत्र बहिर्मुख प्रसरं ग्रसति भस्मरी, ये तत्र कवलीक्रियते। अहमर्धेन यत्र अदमंशः कवलीक्रियते तत्र भवति घस्मरः। तो प्रथनकेत प्रथायाः सृष्टिप्रसरं या स्वस्मिन् प्रविलापयति तत्तान् अत्तुं ये अदलिरि ये घसलिरि आदेशः भवति अधवक्षण इत्यस्य, ततः भवति घस्मरि। अदलिरि घस्मरि तत्र सा स्वभावतः एव इदङ्कारास्पदं प्रतियोगिनं ग्रसितुं स्वभावतः एव उद्यतावर्। तो सा पंचवाहमय शक्ति गर्भिणी प्रथनकेतघस्मरी भवती भाससे। भवत्याः तत्र किं भवति? स्वप्रकाशात्मना स्वप्रकाश संविद रूपतया भवत्याः प्रत्यभिज्ञानं भवति। यद्वा भवती तत्र न विराजमाना वर्तते। निर्विकल्पे तत्र इदङ्कारास्पदत्वेन भगवत्याः यद्वा शिवस्य स्वप्रकाशात्मना शिवस्य तत्र भासनं न भवति, अत एव स्वात्माभेदेनैव तत्र भाससे इति स्वात्माभेदेन भगवत्याः प्रत्यभिज्ञानं भवति। प्रभुनौली जी स्वामी। अच्छा जी। निर्विकल्पे समाधौ निद्रायां च शिवशक्तियो नैरन्तर्यं सामरस्य रूपं संपद्यते। निद्रायां च इति चकारेण ये तत्र वेदान्तीनाम् और दक्षिणे एकः रामचंद्र महाभागा केचन कैवल्याद्वैतवादिनः अपि सन्ति। तेषां मते तुरीयावस्था न भवति एव, सुषुप्ति एव बौद्धादिषु इव यथा बौद्धानां सुषुप्ति साक्षिणी काचित् वृत्तिः न भवति बौद्धानां मते, एवं मते कैवल्याद्वैतिनां मते अपि सुषुप्तिरेव भवति। तो सुषुप्ति साक्षिणी काचित् वृत्तिः न भवति, तो तान् उद्दिश्य तेषु अपि केचन शैवागमिकेषु समाविष्टाः तेषां मतमपि अत्र उपन्यस्तं। निर्विकल्पे समाधौ निद्रायां च
शिवशक्त्योः नैरन्तर्यं सामरस्य रूपं सम्पद्यते। अत एव तदानीं शक्तिः निरन्तरचिदम्बरात्मिका भवति। तो निद्रायां निर्विकल्पसमाधौ वा अविशेषेणैव शक्तेः चिदम्बरात्मकत्वं न भवति। तत् चिदम्बरे न निवसति, किन्तु साक्षात् चिदम्बर एव। सूक्ष्मम् आकाशं स्थूलाकाशम् अतीत्य, सूक्ष्माकाशम् अतीत्य, चित्ताकाशम् अतीत्य, चिदाकाशम् अतीत्य परमाकाशे परमाकाशरूपिणी एव साक्षात् तत्र विराजमाना। महाव्योमाकारे त्वदनुभवशीलो विजय। जगत्काये कृत्वा तमपि हृदये तच्च पुरुषे पुमांसं बिन्दुस्थं तमपि वर्णादाख्य गहने। तदानीं च आपन्नया शक्त्योपरुद्धः शिवोऽर्थप्रकाशरूपं सर्गं न करोति। तदानीं शक्तिः चिदार्णव स्वरूपस्य शिवस्य वेलयति व्यपदिश्यते। विमर्शवेलायाम् अवरुन्धः तिष्ठति प्रकाशात्मा शिवः। तो तत्र वेलावत् तटवत् यथा वेलयो उपरन्तो महोदधेः न बहिर्समुपसर्पति। बहिः नाम समुद्रात् बहिः तत्र भूम्यादौ न उपसर्पति। तदानीं च सोपादान बहुदानां बुद्धीनां शक्तौ प्रविलयात् निराश्रया संविदरूपा बुद्धिवृत्तयोऽपि आपगाः स्थानीयाः। आपगाः समुद्र एव। आपगास्थानीयाः चिदर्णव नैरन्तर्यवत्यां शक्तौ एव लयं यान्ति इति एताम् आगमदर्शनस्थितिम् उपदिशन् तन्मुखेन मातरं स्तौति। त्वं निरन्तरचिदम्बरात्मिका तं निरन्तरचिदम्बरात्मिका वेलयाम्बतुलिता दयाम्बुधे निलयाम्बतुलिता दया त्वय्यमूर्झटिति संविदापगाः त्वय्यमूर्झटति संविदापगा पूर्णतां ददति निर्निकेतना। पूर्णतां च विनिर्निकेतना। त्वं दयाम्बुधे शिवः। तुलिता दयाम्बुधे दयायाः। अत्र दया नाम शिव एव। शिवस्य दयाम्बुधेर्दयासमुद्रस्य बेलारूपेण स्थिता। यतो हि भगवती इदानीं तत्र शिवयोः सामरस्यापन्ना भवति शिवस्य अनुग्राहिका शक्तिः। ये पञ्चसु कृत्येषु प्रामुख्यम् अनुग्रहस्य एव भवति इति महेश्वराभिनवगुप्तः। वेलया अम्बतुलिता दयाम्बुधेः। तर्हि एव दया नाम अनुग्रह, द्रावणोऽनुग्रह। दयाम्बुधेः बेलयाम्बतुलिता। तर्हि एव त्वं भवती बेलया तुलिता। बेलावत् बेलया भवत्याः उपमा क्रियते। त्वं निरन्तरचिदम्बरात्मिका। स्वतः चिदम्बरात्मिका सती अपि दयाम्बुधेः बेलारूपेण तिष्ठसि। त्वयि अमूः झटिति समुद्रापगाः यद्वा नद्यः झटिति पूर्णतां ददति निर्निकेतना। यावत् पूर्वं यथा नद्यस्यन्दमाना समुद्रे अस्तं गच्छन्ति नामरूपे विहाय। यथा नद्यस्यन्दमाना अमूः संवित् नानाविध संवित् ऐक्यरूप्यात् न भिद्यते सा भगवती वर्तते। यानि शब्दस्पर्शरूपरसगन्धात्मिका संवित् इन्द्रियादिद्वारेण कर्णेन्द्रियेभ्यः प्रत्याहृता संवित् चिदाम्बुधौ लीनं चिदाम्बुधौ यदानीं प्रविलापनम् इच्छन्ति। प्रविलापनम् अनुमुख्येन यदानीं प्रविलीयन्ते तदानीं झटिति तत्र यतो हि कालज्ञानादिकरणक्षणस्य तत्र अधिकरणक्षणं तत्र न भवति। त्वयि अमो झटिति संविदापक नाना शब्दस्पर्शादयो वेद्या वैचित्र्यात् जागरे पृथक् इत्यादि शब्दस्पर्शादया यः संविदः आदिरूपेण संविदः प्रसरः ततः व्यावृत्तः सन् झटिति संविदापका त्वयि पूर्णतां ददति। निर्निकेतनाः सखी तत्र निर्निकेतना तत्र आश्रयाभावात् निराश्रिताः
सन्तः संवित् शब्दस्पर्शादिका रूपेण विभक्ता संवित् यदानीं परमेश्वरे बेलारूपेण विमर्श बेलारूपेण समुद्रस्थानीयं स्वप्रकाशात्मानं परमेश्वरं यदानीं वेलारूपेण किं करोति वेलारूपेण अवरुन्धते तदानीं भवति एतासां वृत्तीनां बहिर्मुखतया प्रसृतायाः संविदाः ऐक्यलौल्यम् एकताम् आपन्नाः ता निर्निकेतनाः सन्ति सा संवित् संविदापदाः पूर्णतां ददति पूर्णे समुद्रेण पूर्णेन समुद्रस्थानीयेन प्रकाश निस्तरंग समुद्रात् समुद्रस्थानीयेन परमेश्वरेण ऐक्यं प्राप्य नद्यः अपि अस्तं गच्छन्ति यथा नद्यः सन्दमाना समुद्रे अस्तं गच्छन्ति नामरूपे विहाय तत्र नामरूपादि निकेतनं विहाय नामरूपादिनिकेतनम् अर्थात् तत्तत् संवित् भेदं भेदं परित्यज्य एकाकारतां प्राप्नोति केन दयाम्बुधेः अत परमेश्वरेण निस्तरंग परमेश्वरेण एकतां प्राप्नुवन्ति स्वतः अपि पूर्णतां ददति पूर्णेन ऐक्यं प्राप्ता अन्तःपूर्णं बहिःपूर्णं पूर्णकुम्भैवार्णवे पूर्णेन स्वप्रकाशात्मना ऐक्यं प्राप्ता संवित् किं करोति स्वयम् अपि पूर्णतां प्राप्नोति अस्य पदसङ्घेयं वा निद्रायां निर्विकल्पसमाधौ च निरन्तरचिदम्बरात्मिकात्वं निरन्तरं व्यवधानरहितं चिदम्बरं प्रकाशात्मकं शिवत्वं यस्याः सा तथा भूता तदात्मिका तद्रूपा त्वं दयाम्बुधेः दयासमुद्रस्य शिवस्य अर्थप्रकाशरूप सर्गोपरोधेन बेलया तुलिता बेलेव तदानीमसि किंच तदानीम अमोह सविकल्प समाधि काले प्रबोध काले च ये सविकल्प समाधि कालाः आगमिकानां स्वच्छंद तंत्रादि रीत्या सविकल्पः समाधिर्भवति सवनी दशायाम् असंख्य समाधिजालैः तत्र पाशजालैः जीवः निबद्धः भवति सविकल्प समाधि काले प्रबोध कालः भवति निर्विकल्प समाधि काले तो निर्विकल्प सविकल्पयोः संधिस्थाने भवति ये संवित शक्ति बेला यथा सरिताः समुद्रादि तटेन निरुद्धाः एवमेव वेलेव निरुन्धे एवं संविदापदाः सूक्ष्मवृत्ति संविदरूपा सरित अत्र सरिताः संविदरूपा सरिताः तत्र नानात्वव्यपेक्षया बुद्धिवृत्तयः अपि तत्तत् संवित् भेदानुरूपेण नानात्वं प्राप्नुवन्ति अतएव संविदरूपा सरिताः इति अत्र बहुवचनं प्रतीयते संविदापगाः बहुवचनं संविदापगाः पूर्णतां ददति पूर्णत्वे एकवचनम् एव पूर्णत्वे तु नानात्वं न भवति भवति वा पूर्णम् एव भवति पूर्णं पूर्णे पूर्णं पूर्णस्य एक एव वचनं भवति एकवचनं पूर्णत्वं हि नाम सद्वितीयत्वाभावः तद्वितीयत्वाभावे पूर्णत्वं पूर्णौ पूर्णाः पूर्णं तन्न भवति पूर्ण एव पूर्णमेव सत्यः झटिति त्वय्येव निरन्तरचिदरुणारूपायाः पूर्णतां समाप्तिं दधति धारयन्ति तो एतावता निर्विकल्पसमाधौ इंद्रिय संविद रश्मयः संविदवृत्तयः बुद्धिवृत्तयः तरंग समुद्रेण ऐक्यं प्राप्य स्वतः अपि पूर्णतां प्राप्नुवन्ति ये गीतासु अपि प्रोक्तम् आपूर्यमाणमचल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामाः यं प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामका समुद्रस्य शान्तत्वात् पूर्णत्वात् अपूर्णत्व भ्रमवशात् इंद्रियाणां बहिर्मुखतया प्रसरः ततः व्यावृत्य यह स्वयं इंद्रिय समुद्रापगाः अर्थात इंद्रिय वृत्तिरूप आपगाः नद्यः समुद्रे अस्तं गच्छन्ति अर्थात नामरूपे विहाय अर्थात तेषां पृथक् पृथक् नामरूपे अपूर्णत्व नामरूपे भवति अपूर्णत्व तत्र स्वनामरूपे विहाय पूर्णेन समुद्रेण चित् समुद्रेण ऐक्यं प्राप्नुवन्ति इति अत्र
ये अस्य रूपकं महाकविना प्रस्तुतम्। व्युत्थाने प्रबोधे सविकल्प समाधो यदम्बरेश्वरी प्रवृतिगोचरी पर्यन्तं पंचधा चक्रम इह प्राग उपवर्णितम्। तस्मिन् निर्विकल्पे समाधो निद्रायां प्रलये वा शिवसामरस्यापन्नात् वृत्ति तद्विषयग्रामात् शक्तित्वात् न पृथक् भवति। तो एक प्रबोधे सविकल्प समाधो तत्र पाशजालः भवति यदानीम् अणुः यदानीं समना उन्मनी समनादशापर्यन्तम् एव समनादशायाम् अवष्टब्धः पाशेन निबध्यते। तो केनचित् शक्तिपातानुग्रहेण यद्वा पाशान् छित्त्वा मलान् अपूय्य यदि निर्विकल्पदशां प्राप्नोति तदनन्तरं ततः व्युत्थानावस्थायां स पुनः समनीदशाम् आपन्नः पाशेन निबध्यते। पंचधा चक्रमिह प्राग उपवर्णितम्। तत्र पंचधा चक्रं पुरा अस्य प्रसंगः आगतः। वृत्ति तद्विषयग्रामात् शक्तित्वात् न पृथक् भवति किन्तु सविकल्पे व्युत्थाने निर्विकल्पे च निद्रायां प्रबोधे च सर्गे प्रलये च स्वरूपेण कारणात्मना च शक्तितत्त्वे स्थितमेव भवति इति आगममार्गं मातुस्तुतिमुखेन उपदर्शयन्नाह। पंचधा प्रभृतवैभवं शिवे पंचधा प्रवृत वैभवं शिवे चक्रमे तदिह गोचरीकृतम्। चक्रमे तदिह गोचरीकृतम्। विश्वभक्ष निरूपाख्य विश्वभक्ष निरूपाख्य चिन्मयात् विश्वभक्ष निरूपाख्य चिन्तमाचिन्मयात् तत्पदाद् गलति नैव जातुचित्। तत्पदात् गलति नैव जातुचित्। तो त्वत्पदे एकवारं तत्र निर्विकल्पपदे प्रविष्टः ततः व्युत्थितः पुनः सविकल्पे पाशजालेन निबद्धः यथावतीव तत्र तस्य यथा पूर्वमेव पशुभावः शून्यप्रमात्रभावं तस्य पुनः उपस्थास्यति तु किमनेन बहु किं तत्र एतेषां प्रार्थनया किं मातुः यद्वा गुरोः अनुग्रहस्य किं प्रयोजनम् अनुग्रहेण किं कृतं तेन हि पंचधा यत् एतत् चक्रं यद् गोचरीकृतं स्यात् विश्वभक्ष निरुपाख्य चिन्मयात् विश्वघसमर महत् चिदोत्कटं व्यामृशामि युगमादिहंसयोः। विश्वघसमर यत् महत् महः अर्थात यत् स्वप्रकाशात्मना उत्कटं चित् उत्कटं नाम चैत्यम् असहमाना चैत्य असहिष्णुत्वात् उत्कटं चित् तादृशं चित् निरुपाख्यं निरुपाख्यं तत्र अन्यत् तत् स्वानुभवैकवेद्यत्वात् विषयस्य तस्य उपमा केनापि दातुं न शक्यते केनापि कथमपि उपमितुं तस्य अतैव निरुपाख्य चिन्मयात् तत्पदात् गलति नैव जातुचित्। सकृदेव तत्पदं संप्राप्य पुनः ततः व्युत्थानं न भवति। ये व्युत्थान और समाधान तत् केवलं तत्र लोकदृष्ट्या व्युत्थितस्य एव दृष्ट्या हो। ये कथमासीत् मया ये लिखितं तद्दिनं शर्वामावाग व्युत्थितानां व्युत्थितस्य नोपपन्नं हि प्रत्यय। सत्यमाचार्य व्युत्थानदशायाम् अन्यथा ग्रहणं भवति। एकस्य अन्यथा ग्रहणं चैत्रेण व्युत्थानदशायां मैत्रः अन्यथा गृहीतः मैत्रेण व्युत्थानदशायां चैत्रः अन्यथा गृहीतः तो उभयोः अन्योन्यग्रहणं तत् नोपपन्नम्। पंचदः प्रभृतवैभवं शिवे चक्रमे तदिह गोचरीकृतं विश्वभक्ष निरुपाख्य चिन्ह। पंचदः प्रसुत वैभवं तो ये वैभवः शिव हे शिवे हे भगवती तव पंचधा वैभवं प्रसृतम। तो एतत् चक्रम गोचरीकृतम एतत् चक्रम यद पुरा ये करणेन्द्रिय संचार यद्वा चक्रम नाम पंचधा सृष्टि स्थिति तिरोधान अनुग्रह इत्यादि पंच पंचक्रम रूपम चक्रम यद गोचरीकृतम। तो तदनंतरम
विश्वभक्ष यस्मिन् विश्वम् इदन्तायाः एकान्ततः यत्र अहमी सर्वधा प्रविलापनं भवति तस्मात् निरुपाख्य चिन्मयात् पदात् जातुचित नैव गलति ततः पुनः प्रत्युवः न भवति यद गत्वा न निवर्तन्ते तद्धाम परमं मम। ये ततः ये परमं धाम यद विष्णोः वैदेषु प्रोक्तं भागवती विभक्तं पुनरिह यत् समेत्य न पतन्ति किं वर्तते शिवं मणि शान्तमुखे कृतान्तमुखे उदरमुपासते यऋषिवर्तमसुपूर्वदिशः परिसरपद्धतिं हृदयमारुणयोदहरं तत उदगादनन्त तव धाम शिरः परमं। ये तव धाम शिरः यस्मात् धामात् यत्र निरुपाख्य चिन्मय धामात् नैव जातुचित गलति ततः पुनः व्युत्थानं न भजते। तो ये तत् केवलं व्युत्थानाभास एव होते। अर्थात यथासंभवं स्वरूपेण कारणात्मना वा सदा शक्तौ विद्यमानम् एव अवतिष्ठत। यानि प्रागुपवर्णितानि शम्भुधामादीनि पञ्चधामानि यश्च आगमेषु प्रसिद्धाः बहुविधा मुद्रा या च निर्निकेतने शिवदत्ते चितिरूपा संवित या च अणुभावाक्रांता जीवरूपा शिवस्य कला अर्णभावाक्रांता अणुभावाक्रांता वा वर्णमातृका रूपा शक्तेः कला तत्सर्वं शक्तेः वृन्दचक्रान्तर्गतम् एव। तो साक्षात्तागम स्थितिम उपदर्शयन् मातरं श्लोकयति। शंभुधामादीनि पंचधाम शंभुधाम किमासी शंभुधाम कति धामानि आसन् पंचधाम शक्तिधाम शंभुधाम पंचधोदितं सिद्धितो परीतजुम्बणः शंभुधाम शक्तिधाम और योगधाम मंत्रधाम। शंभुधाम शक्तिधाम मंत्रधाम योगधाम न योगधाम मंत्रधाम इति पंचविधः यत् धाम पुरा प्रोक्तं तत्र पंचधा विवृत पंचधा ये जातं पंचधा प्रवृत वैभव पंचधा विधं पंचधाम अपि धाम यद् भवति मुद्रया समं या च संविद निकेतनाश्रय मुद्रया समं अस्य कृते पुनः पुरा यत् करंकिणी लेलिहाना खेचरी गोचरी इत्यादि मुद्राणां पुरा निरूपणम् आसीत्। ता एव पंचधामसु पंचचतुर्षु धामसु मुद्राः ता एव अत्र प्रासंगिका। मुद्रा समं या च संविदनिकेतनाश्रये यानुभावकलिता कला च यत् सर्वमम्ब तव वृन्दचक्रम्। तो तदनन्तरं व्युत्थानदशायां यत्किमपि स्फुरति तत्सर्वं भगवत्याः वृन्दचक्रगं भगवत्या वृन्दचक्रे तत्सर्वम् अन्तर्भूतम्। मुद्रया यद्धाम भवति पंचविधा चतुर्विधं वा धाम मुद्रादि सहितं यद्धाम भवति समं यद्धाम भवति संविद अनिकेतनाश्रये यः अणुभावकलिता कलाः सन्ति तत्सर्वं तव वृन्दचक्रगं तत्सर्वं तव वृन्दचक्रे अन्तर्भूतम्। इतः परं श्वः अस्य व्याख्यानं श्वः अध्येष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासे नारायण। स्वामी